ఆలవటములట క్రమముతో శ్రీ వెంకటరాయనికి నిత్య పూజలివివు నిరిచిననో ప్రత్యక్షమైనట్టి పరమాత్మునికి నిత్య పూజలివివు నిరిచిననో ప్రత్యక్షమైనట్టి పరమాత్మునికి నిత్య పూజలివివు పున్నమి గరుడు సేవ ఈ నెల 10వ తేదీ ఆదివారం రాత్రి 7 గంటలకు తిరుమల నుండి ప్రత్యక్ష ప్రసారం కంటి అఖిలాండ కర్తనది కుని గంటి కంటి నఖములు వీడు కొంటి నిజమూర్తి గంటి కంటి అఖిలాండ కర్తనది కుని గంటి కంటి నఖములు వీడు కొంటి నిజమూర్తి గంటి కంటి అఖిలాండ కర్త నది కుని గంటి కంటి నఖములు వీడు కొంటి నిజమూర్తి గంటి పున్నమి గరుడు సేవ ఈ నెల 10వ తేదీ ఆదివారం రాత్రి 7 గంటలకు తిరుమల నుండి ప్రత్యక్ష ప్రసారం మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్లో వెంకటేశ్వర భక్తి ఛానల్ ప్రేక్షకులకు వరలక్ష్మి వ్రతం శుభాకాంక్షలు. అమ్మవారి అభిషేకం తిరుచానూరు నుండి ప్రత్యక్ష ప్రసారం. సమర్పిస్తున్న వారు గోపురం పసుపు మరియు కుంకుమ. సహ సమర్పిస్తున్న వారు స్వర్ణపురి ఎన్ఎస్ జ్యువెలరీ సేలం. వివాహం, పండుగ, పూజ అన్నిటికీ ముఖ్యం గోపురం పసుపు పొడి మరియు కుంకుమ. గోపురం పసుపు పొడి, కుంకుమ మరియు అగరవత్తులు. అది నే కాకు స్వర్ణపురి ఏఎన్ఎస్ జ్యువెలరీ. అది నా కోసరం. అయ్యో ఎనకు మట్టుందా? ఇది కండిపా ఎండ్రదాకు. స్వర్ణపురి ఏఎన్ఎస్ జ్యువెలరీ ఇది నంబల్దు. స్వర్ణపురి ఏఎన్ఎస్ జ్యువెలరీ సేల. పవిత్రేణ ఆత్మానం పునదేశదా సహస్రధారేణ పవమాన్య పునంతుమా ప్రజాపత్యం పవిత్రం శాంతి. Thank you.
हिरण्यवर्णां हरिणीं सुवर्णरजतस्तजां राम हिरण्मयीं लक्ष्मीं जातवेदो महावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मादेवीर्जुषदा सुस्पितां हिरण्यप्राकारा महद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां स्वामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्यतां त्वां वृणे आदित्यवर्णे तपसधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायां तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवसकीर्तिश्च मणिना सह प्रादर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मी नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टा करीषिणी ईश्वरेकं सर्वभूतानां त्वामिहोपह्वये श्रियं मनसः काममाकृतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्तमेन प्रजाभूता मयि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्त स्निग्धा निचिक्लीतवस मे गृहे देवीं मातरं श्रियं वासय मे कुले आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां
हेमालिनी सूर्याम हिरण्मयीम लक्ष्मीम जातवेद महावह जातवेद लक्ष्मी मनपगामिनी यस्याम हिरण्यं प्रभुतंगावोदा स्यास्वान विन्देयं पुरुषानः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनानकुले त्वत्पादपद्मं मयि सन्निधत्स्वा श्रियै जातश्च जा निर्याजश्च जम्बजरितृभ्यो दधातु श्रियं वसाना अमृतत्वमायन् भवन्ति सद्यः समिधा श्रिय एवैनन्दच्छ्रिया मा दधाति सन्ततमृजावषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः एवं वेदा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भौमिर्भौम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थे ते देव्यदि ते क्यमन्नादमन्नाद्यायादधे आयङ्गः प्रश्निरग्रमे दशनन् मातरं पुनः पितरं च प्रजान् स्वाहा एकं श्रद्धामविराजति वाक् पतङ्गाय शिश्रिजे प्रत्यस्य वहत्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्याख्यन्महिषस्वः यत्त्वा क्रुद्धः परमपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वद्दीपयामसि यत्ते मन्यपरो तस्य पृथिवी मनोदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितृणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सजने सत्याजने सीता समद्रवती सावित्री हनो देवी मह्यकी महधरणी महर्व्यतिष्ठा शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसित इह वायुमति जलसजनी श्रियन्धाराजा सत्य परिमेदिनी स्वपरिधत्तङ्गाया विष्णुपत्नी महीं देवी माधवी माधव प्रिया लक्ष्मी प्रियसखी देवी नमाम्यच्युतवल्लभा धनुर्धराजै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात् धनुर्धराजै विद्महे
विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणामृतस्य गोपा पुण्यामस्य उपशृणामि वाचम् महीं देवीं विष्णुपत्नीमजूर्या प्रतिचे मे नागं हविषाय जामः त्रेधा विष्णुरुर्गाय विचक्रमे महें देवं पृथिवे मन्तरिक्ष तच्छृणीति श्रव इच्छमाना पुण्यगश्लोकं यजमानाय कृण्वति गृणाहि हृदवति सवितराधिपत्यै पयस्वतिरन्तिराशानो अस्तु ध्रुवादिशां विष्णुपत्न्यघरास्येशाना सहसयामनता बृहस्पतिर्मातरे स्वदवायुस्सन्धवानावादा अभिनो गृणन्तु विष्टम्भदिव धरुण पृथिव्या अस्येषा न जगतो विष्णुपत्नी सन्नामित्रः संवरुणः सन्न भवत्वर्यमा सन्न इन्द्र बृहस्पतिः सन्न विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः सन्नो मित्रस्य वरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरक्रमः नमो ब्रह्मणे नमस्ते वाय त्वमेव प्रत्यक्षं ब्रह्म ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश कृतमवादिश सत्यमवादिश तन्मामावीत् तद्वक्तारमावीत् आवीन्माद्वक्तारम् शान्ति शान्ति शान्तिः सहनाभवतो सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषा वहै ॐ शान्ति शान्ति शान्तिः नमो वाचे याच दिता याच अनुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नम ऋषिभ्यो मन्त्रग्रद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृत मन्त्रपतयः परादुर्माहमृषि मन्त्रकृत मन्त्रपते परादां वैश्वदेवीं वाचमुद्यासकं शिवामदस्तां जुष्टां देवेभ्यश्चर्म मे यो शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म
ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानौ मृत्या मा पातं प्राणापानौ मामाहासिष्टम् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासकम् शुश्रोषेण्या मनुष्येभ्यस्तम् मा देवान्तु शोभायै पितरनुमदन्तु ॐ शान्ति शान्ति शान्तिः सच्छय्यरावृणीमहे गातय्यज्ञाय गातय्यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ध्वन्द्विगातु भेषज शन्न अस्तु द्विपदे सञ्चतुष्पदे शान्ति शान्ति शान्तिः शन्नो वातः पवताम् मातरि श्वासन्नस्तपतु सूर्यः अहानि सम्भवन्त नश्यकं रात्रिः प्रतिधीयत समुशनव्यच्छतु समादित्य उदेतु नः शिवा नश्यन्तमा भव सुमृडीका सरस्वती मा देव्यामसन्दृशे क्रीडायै स्त्वशिवास्तु मध्वास्तु मन्दो भूयास्त्वमावास्तच्छिक्ष्मक्यवास्तु स भूयाद्यो स्मान्देष्टियं च वयं द्विष्मः प्रतिष्ठासे प्रतिष्ठावन्त भूयास्मप्रतिष्ठायाश्चेत्स्वाक्य प्रतिष्ठस्य भूयाद्योस्मान् वेष्टियं च वयम् स्मः आवातवाहि भेषजं विवातवाहि यद्रपः रगं हि विश्वभेषज देवाना तोतयीयसे वा विमौ वातौ वात आसिन्धुरापरावतः लक्षं मे अन्य आवातु परा वातु यद्रपः यतत वातते गृहे भृतस्य निधिरहितः तदा नादेहि जीवसे तदा नादेहि भेषज तत न मह आवह वात आवातु भेषज सम्भर्मय भर्ना हृदे प्रणा इन्द्रस्य गृहसितं त्वा प्रपद्ये स गुश्य स्वाहा सहायन्मे अस्ति तेन प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भुवः सुवः प्रपद्ये वायं प्रपद्येन आर्ताम्
देवतां प्रपद्ये स्मानमाघनं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरम् बृहदग्नया पर्वताश्च यया पाद स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानौ मृत्युर्मापतं प्राणापानौ मामाहाशिष्टं मयि मेधा मये प्रजा मयि अग्निस्तेजोदधातु मयि मेधा मये प्रजा मयेन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सार्या भ्राजो दधातु द्यभिरक्तभिः परिपातमस्मा नरेष्टेभिरश्विना सौभगेभिः तन्न मित्रवर्णमा महन्तामदिति सिन्धु पृथिवी उत द्यौः कल्याणश्चित्र अभवदोति सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यमदानाम् मगं हेष्ठमत्सदन्धसः विराजितारुदेवसु अभीषुनः सखे नाम विता चरितृणा शतं भवस्युतिभिः त्वया सुपर्णा उपसेदु प्रियमेधर्षय माधमानाः अपध्वान्तमुर्नु हि बुद्धिचक्षु मुमध्यस्मान्निधयेव बद्धान् सन्नादेवीरभीष्टय आपो भवन्तु पीतये संयरभिश्रवन्तु नः ईशानावार्याणाम् क्षयन्ति शर्षनेन अपयाचामि भेषज सुमित्रा न आप ओषधयः सन्तु धर्मित्रास्तस्मै भूयासुर्योस्मान् स्वेष्टियं च वयम् स्मः अपहेष्ठमय भुवस्तान ऊर्जे दधातना महेरनाय चक्षसे यव शिवतमोरसस्तस्य भाजयते हना उषदेरिव मातरः तस्मारङ्गमवभूयस्य क्षजाय जिन्वथा आपोजनयथा जनः पृथिवी शान्ता साक्षिणा शान्ता सामे शान्ता शुचक समयतु अन्तरिक्षकं शान्तं तत्त्वायुना शान्तं तन्मे शान्तकं शुचकं समयतो यौ शान्ता सादित्येन शान्ता सा मे शान्ता शुचक समयतु पृथिवी शान्तिरन्तरिक्षकम् शा